अथ वाल्मीकीय रामायणं बालकाण्डं विंशः सर्गः। तच्छ्रुत्वा राजसार्दूलो विश्वामित्रस्य भासितं मुहूर्तमिव निःसंज्ञः संज्ञावानिदमब्रवीत्। उणषोडशवर्षो मे रामो राजीवलोचनः नायुध्य योग्यतामस्य पश्यामि सह राक्षसे। इयमक्षोहिणीसेना यस्याहं पतिरीश्वरः अनया सहितो गत्वा यद्वाहं तैनिसाचरेः। इमे शूराश्च विक्रांता भृत्वा मेस्त्र विशारदः योग्यरक्षो गणे योद्धुं न रामं नेतुमर्हसि। अहमेव धनुष्याणि गुप्ता समरमूर्धनि यावत् प्राणान् धरिष्यामि तावत् योत्से निसाचरेः। निर्विघ्ना व्रतचर्यासा भविष्यति सुरक्षिता अहं तत्र गमिष्यामि न रामं नेतुमर्हसि। वालो ह्याकृतविद्यश्च न च वेत्ति वलावलं न चास्त्रबलसंयुक्तो न च युद्धविशारदः न चासौरक्षसंयोग्यः कूटयुद्धा हि राक्षसः। विप्रयुक्तो हि रामेण मुहूर्तमपि नोत्सहे जीवितुं मुनिसार्दूलं न रामं नेतुमर्हसि। यदि वा राघवं ब्रह्मन् नेतुमिच्छसि सुब्रत चतुरङ्गसमायुक्तं मया सह च तं नय। षष्टिर्वर्षसहस्राणि जातस्य मम कौशिक कृच्छेणोत्पादितश्चायं न रामं नेतुमर्हसि। चतुर्नामात्मजानां हि प्रीतिः परमिका मम ज्येष्ठे धर्म प्रधाने च न रामं नेतुमर्हसि। किम्बिर्या राक्षसास्ते च कस्य पुत्राश्च के च ते कथं प्रमाणः के चैतान् रक्षन्ति मुनिपुङ्गव कथं च प्रतिकर्तव्यं तेषां रामेण रक्षसां। मामा कैर्वा बलैर्ब्रह्मन् मया वाकूटयोधिनां सर्वं मे संस भगवन् कथं तेषां मया रणे। स्थातव्यं दुष्टभावानां वीर्योत्सिक्ता हि राक्षसः। तस्य तद्वचनं श्रुत्वा विश्वामित्रोऽभ्यभासत पौल्यस्त्य वंश प्रभवौ रावणो नाम राक्षसः। स ब्रह्मणा दत्तवरस्त्रैर्लोक्यं बाधते भृशम महाबलो महावीर्यो राक्षसैर्बहुभिर्वृतः। श्रूयते च महाराज रावणो राक्षसाधिपः साक्षाद् वै श्रवणभ्राता पुत्रो विश्ववसो मुनेः। यदा न खलु यज्ञस्य विघ्नकर्ता महाबलः तेन संचोदितौ तौ तु राक्षसौ च महाबलौ मारीचश्च सुबाहुश्च यज्ञ विघ्नः करिष्यतः। इत्युक्तो मुनिना तेन राजो वाचो मुनिं तदा नहि शक्तोऽस्मि संग्रामे स्थातुं तस्य दुरात्मनः। स त्वं प्रसादं धर्मज्ञ कुरुष्व मम पुत्रकै मम चैवाल्प्य भाग्यस्य दैवतं हि भवान् गुरुः। देव दानव गन्धर्वा यक्षः पतग पन्नगः न सक्ता रावणं सोढुं किं पुनर्मानवायुधि। स तु वीर्यवतां वीर्यमादत्ते युधि रावणः तेन चाहं न शक्तोऽस्मि संयोद्धुं तस्य वावलेः। स बलो वा मुनिश्रेष्ठ सहितो वा ममात्मजेः। कथमप्यमरप्रख्यं सङ्ग्रामाणामकोविदं वालं मे तनयं ब्रह्मन्नैव दास्यामि पुत्रकम्। अथ कालोपमौ युद्धे सुतौ सुन्दोपसुन्दयोः यज्ञविघ्नकरौ तौ ते नैव दास्यामि पुत्रकम्। मारीचश्च सुबाहुश्च वीर्यवन्तो सुशिक्षितौ तयोरन्यतरं योद्धुं यस्यामि सहृद्गणः। अन्यथा त्वनुनेष्यामि भवन्तं सह बान्धवः। इति नरपतिजल्पनाद्विजेन्द्रं कुशिकसुतं सुमहान् विवेशमन्युः
सुहुत इव मुखेऽग्निराज्य सिक्तः समभवदुज्ज्वलितो महर्षिवह्निः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे विंशः सर्गः।